नवरात्रो गच्छति गच्छति नवरात्रो भवति भवति नवरात्रो गच्छति गच्छति नवरात्रो भवति गोविंद नवरात्रो भवति भवति नवरात्रो नवरात्रो भवत्यभिभूर्वमभिभूर्वं भवति नवरात्रो नवरात्रो भवत्यभिभूर्वं नवरात्रै भवत्यभिभूर्वमभिभूर्वं भवति भवत्यभिभूर्वमेवैवाभिभूर्वं भवति भवत्यभिभूर्वमेव अभिभूर्वमेवैवाभिभूर्वमेवास्मिन्नस्मिन्नेवाभिभूर्वमभिभूर्वमेवास्मिन्नो अभिभूर्वमित्यभिभूर्वम् एवास्मिन्नस्मिन्नेवैवास्मिन्नेजस्मेजोऽस्मिन्नेवैवास्मिन्नेजः अस्मिन्नेजस्मेजोऽस्मिन्नस्मिन्नेजो दधाति दधाति तेजोऽस्मिन्नस्मिन्नेजो दधाति तेजो दधाति दधाति तेजस्तेजो दधाति जो दधाति तेजस्तेजो दधाति यः दधाति जो दधाति दधाति यो कामयामि यो कामयामि यो दधाति दधाति यो कामयामि यो कामयामि यो कामयामि यो कामयामि स्यात् यो कामयामि यो कामयामि स्यात् यो कामयामि स्यात् यो कामयामि स्यात् सर्वस्यात् यो कामयामि स्यात् योगामयामि विद्योगामयामि स्यात् सर्वस्यात् स्यात् नवरात्रेण नवरात्रेण तस्यात् स्यात् नवरात्रेण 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 यजेत यजेत नवरात्रेण नवरात्रेण यजेत नवरात्रेण यजेत यजेत नवरात्रेण नवरात्रेण यजेत प्राणाय यजेत नवरात्रेण नवरात्रेण यजेत प्राणाः नवरात्रेणेति नवरात्रेण यजेत प्राणाय यजेत यजेत प्राणाहि प्राणाय यजेत यजेत प्राणाहि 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 वै प्राणा